जय भोलेनाथ की। देखिए, भोलेनाथ का 108 नाम मैं बताने जा रही हूँ, ठीक है। सावन महीना हो या कोई महीना हो, हर सोमवार को आप 108 नाम भगवान के मंदिर पर या अपने घर में आप कर सकते हैं। भगवान शिव के 108 नाम। ओम महाकाले नमः, ओम रुद्रनाथे नमः, ओम भीमशंकर नमः, ओम नटराज नमः, ओम प्रलयंकार नमः, ओम चंद्रमौली नमः, ओम डमरुधारी नमः, ओम चंद्रधारी नमः, ओम भोलेनाथ नमः, ओम कैलाशपति नमः, ओम भूतनाथ नमः, ओम नंदराज नमः, ओम नंदी की सवारी नमः, ओम ज्योतिर्लिंग नमः, ओम मल्लिकार्जुन नमः, ओम भीमेश्वरे नमः, ओम विषधारी नमः, ओम बम भोले नमः, ओम विश्वनाथ नमः, ओम अनादिदेवे नमः, ओम उमापति नमः, ओम गौरापति नमः, ओम गणपिता नमः, ओम ओंकार स्वामी नमः, ओम ओंकारेश्वरे नमः, ओम शंकर त्रिशूलधारी नमः, ओम भोले बाबा नमः, ओम शिवजी नमः, ओम शंभु नमः, ओम नीलकंठ नमः, ओम महाकालेश्वरे नमः, ओम त्रिपुरधारी नमः, ओम त्रिलोकीनाथ नमः, ओम त्रिनेत्रधारी नमः, ओम बर्फानी बाबा नमः, ओम लंकेश्वरे नमः, ओम बर्फानी बाबा नमः, ओम अमरनाथ नमः, ओम केदारनाथ नमः, ओम मंगलेश्वरे नमः, ओम अर्धनारीश्वरे नमः, ओम नागार्जुन नमः, ओम जटाधारी नमः, ओम नीलेश्वरे नमः, ओम जग पालनकर्ता नमः, ओम नागधारी नमः, रामेश्वरे नमः, ओम गलसर्पमालाधारी नमः, ओम दीनानाथ नमः, ओम सोमनाथ नमः, ओम जोगी बाबा नमः, ओम भंडारी बाबा नमः, ओम बमलेहरी नमः, ओम योगीश्वरे नमः, ओम गौरी शंकर नमः, ओम शिवाकांत नमः, ओम महेश्वराय नमः, ओम महेश नमः, ओम संकटहारी नमः, ओम महेश्वरे नमः, ओम रुंडमालाधारी नमः, ओम जगपालनकर्ता नमः, ओम पशुपति नमः, ओम संगमेश्वरे नमः, ओम दक्षेश्वरे नमः, ओम मणिमहेश नमः, ओम घृणेश्वरे नमः, ओम अनादि नमः, ओम अमर नमः, ओम आशुतोष महाराज नमः, ओम विलोकेश्वरे नमः, ओम अचलेश्वरे नमः, ओम लोकानाथ नमः, ओम अनादिदेवे नमः, ओम आदिदेवे नमः, ओम देवेश्वरे नमः, ओम प्राणनाथ नमः, ओम शिवं नमः, ओम महादानी नमः, ओम शिवदानी नमः, ओम पातालेश्वरे नमः, ओम अभयंकर नमः, ओम धुधलेश्वरे नमः, ओम सर्पधारी नमः, ओम त्रिलोकी नरेश नमः, ओम हठ योगी नमः, ओम बिलकेश्वरे नमः, ओम नागाधिराज नमः, ओम सर्वेश्वरे नमः, ओम उमाकांत नमः, ओम चंद्रबाबा नमः, ओम त्रिकालदर्शी नमः, एम त्रिकालधारी नमः, ओम त्रिलोकीन स्वामी नमः, ओम महादेवी नमः, ओम महादेवे नमः, ओम घटशंकर नमः, ओम मुक्तेश्वरे नमः, ओम नटरेश्वरे नमः, ओम गिरजापति नमः, ओम भद्रेश्वरे नमः, ओम त्रिपुरनाशी नमः, ओम निजलेश्वरे नमः, ओम किरातेश्वरे नमः, ओम जागेतेश्वरे नमः, ओम अभूतपति नमः, ओम भीलपति नमः, ओम जीतनाथ नमः, ओम विश्वेश्वरे नमः, ओम भूतेश्वरे नमः, ओम बैजू बाबा नमः, ओम नागेश्वरे नमः, ओम नमः शिवाय। कर्पूरी गौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। बोलो भोलेनाथ की जय, बोलो भोलेनाथ की, माता पार्वती की जय। आप लोग इसका ज़रूर अध्ययन करिए, बहुत लाभ देता है। बम बम भोले।